ओम श्री सद्गुरु चरणारविन्दाभ्यां नमः। अथ श्री राघवेन्द्र ध्यानम्। ओम तप्त कांचन संकाश मक्षमालांक मंडलम् दोर्भ्यां दधानं काशार वसनं राममानसम् योगींद्रतीर्थवंद्यां तुलसीदामभूषितम् ज्ञानभक्तितपःपूर्णं ध्यायेत् सर्वार्थसिद्धये। अथ श्रीराघवेन्द्रस्तोत्रम्। ॐ श्रीपूर्णबोधगुरुतीर्थपजोऽब्धिपारा कामारिमाक्षविषमाक्षशिरःस्पृशन्ती पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वजभक्तिबद्धः अघाद्रिसंभेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु मां सदायम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनोऽव्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयः सुरनदीमुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापापहस्तम् श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाजे यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड्गुरुर्मे स्याद्भजापहः ज्ञानभक्तिसुपुत्रायुर्यशश्रीपुण्यवर्धनः प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौङ्क्षमुखाजे चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः
जपिताद्भावितान्नित्यभिष्टार्थास्युर्न संशयः हन्तु नः काजजान् दोषादात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रये नित्यम् प्रार्थनां यः करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमा लोके राघवेन्द्रो महायशाः श्रीमद्भवद दुग्धाब्धिचन्द्रोऽवतु सदा नघः सर्वयात्रा फलावाप्त्यै यथा शक्ति प्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतम् जलम् शिरसाधारयाम्यद्य सर्वतीर्थफलाप्तरे सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धये संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविशेषमुद्धर गुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिस्यादेडमूकोऽपि वाक्पतिः पूर्णाजुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्बृन्दावनवासाद्य पङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणानेन जः कुर्यात् प्रदक्षिणनमस्कृति स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत् स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परवादिजयो दिव्यज्ञानभक्त्यादिवर्